पद्मासनसहस्रमुकुट पञ्चवक्त्रनेत्रं 16 वज्र खड्गपूर्वे दक्षिणाङ्गे वहन्त नागपाशघण्टाडम्बरभूषितं चाङ्कुशवामभागे नानालङ्कारदीप्त स्फटिकमणिं पार्वती नमामि। ॐ नमः शिवाय। गणेश्वर महादेवाय सर्वारिष्टभण्डनाय सर्वविघ्न विनाशाय नमः शिवाय, नमः शिवाय, त्र्यम्बके शिव। ॐ नमः शिवाय। ध्यायं महेश्वर चारुचन्द्रावतसं रत्नाकुलपुज्वलं पुरुषु मृगोरावित्यस्तं प्रसन्नः पद्मासीन समतन्तु मौनानि व्याघ्रबुद्धिवसनं विश्वद्या विश्ववन्द्या निखिलभय पञ्चवक्त्रनेत्रम्। ॐ नमः शिवाय, ॐ नमः शिवाय, ॐ नमः शिवाय। ॐ जटाटविगळज्वलं प्रवाहप्लावितस्थले गळवालम्बलम्बितं भुजङ्गतं मालिका डमड्डमड्डमड्डम निनादवडनमरोज चकारतं तदनवतनोतन शिव शिव। जटाकटाह संभ्रमं भ्रमनिलम्बनिर्झरि विलोकविच्युवल्लरि विराजमानमुद्धरि धग धग धगज्ज्वल ललाटपटभावके किशोर चन्द्रशेखर रति प्रतिक्षण धराधरेन्द्र नन्दिनी विलासबन्धुवन्दर स्फुराधिगन्धि प्रमोदमानसे कृपाकटाक्षधरणी निरुद्धदापति कुतिजिगम्बरे मन विनोदवतवस्त्रि जटाभुजङ्गस्मङ्गल प्रणस्मणामणि प्रभु कदम्ब कुकुमद्रव विलिप्तकवले मदान्त सुन्दर स्फुरत भूतर्मद्रि मनोविनोदवतं विभत्तुतर्ति ललाट तद्रुञ्जय धनञ्जय भुलिङ्गवारि पीतपञ्चसायक नवनिलिम्बनायक सुधामयुगलकं विराजमानसकरं महाकपाळि सम्पति श्री जटामतनं नमः शिवाय, नमः शिवाय, नमः शिवाय। त्रयं शिव। ॐ नमः शिवाय।